भवानी त्वत्पाणि ग्रहण परिपाटे फलमिदं भवते संसारवनोत्तम विजय स्नानम् ओम विजयन्तरो कवटिनो विजयो मानवामुदाने ते पुनः सुतोदकृष्णारम् सर्वसुद्धवालो महिमालस्यासिनः श्वेतः श्वेताक्षोरुदशेरुणाय पशुपतये प्रणायाम अवनिपतां रौद्रानभोरूपाः पारजन्याः श्रेष्ठते लक्ष्मीशुभ्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमशनुर्व्याप्तं मायुषन्निखानां हुं मयिखानां सर्वलोकं मयिखानः ॐ हरिः ओं मां शुद्धबालां सर्वशुद्धबालो मणिमालास्तयासिनः श्वेतः श्वेताक्षोरुस्ते रुद्राय पशुपतये प्रणायाम अवृद्धारौद्रानभोरूपाः पारजन्याः ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात् भगवते शाम्भोदा शिवाय नमः पुनः तीर्थजलस्नानम् ओम हरिः ओम ओम हरिः ओं मां शुद्धबालां सर्वशुद्धबालो मणिमालास्तयासिनः श्वेतः श्वेताक्षोरुस्ते रुद्राय पशुपतये प्रणायाम अवलिप्तानौद्रानभूरूपाः पारजन्याः पुनः तीर्थस्नानं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणः प्रियमदङ्गमदात्पहारं वाराणसीं पुरपतिं भजविश्वनाथम् तीर्थस्नानान्ते पुनः वस्त्रं इवाशुभाषाः परिवेतयागाः सौश्रेयान् भवति जायमानः तं धीराः स्वाध्योनशादेवयन्तः वस्त्रम् उपवस्त्रं समर्पयामि भगवते शाम्भोदा शिवाय नमः पुनः यज्ञोपवीतम् प्रजापतिया सहजं पुरसदात् आयुष्यमग्रं प्रतिमुञ्जशुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतान्ते विराट्नीं जलं समर्पयामि आचमन्यान्ते पुनः तस्मानुलेपनम् ओम पिता भद्रमाले सरलमसनं दीपटधरो जटाधारी कंठे भुजगपतिहारी पशुपति कपाली भूतेश भजति जगदीशैकपदवीं भवानी त्वत्पाणि ग्रहण परिपाटे फलमिदं नमोच्छाकांक्षा भववांछा पिटनभि न विज्ञानापेक्षा शशिमुख सुखेच्छा पिन पुनः अदस्वाम संयाजे जननी जननं ज्ञातु मम वै ददानि रुद्राणि शिव शिव भवानी गिरपदा पूर्वतः श्री पार्वती देवी नमः नूरान्वितं समर्पयामि ओम हरिः ओम माल्यादीन सुगंधीनि मालित्यादीन वै प्रभो मया हृतानि पुष्पाणि पूजार्थं तद्गृह्यता ओम नमो बिलमिने च कवचिने च नमः बलमिने च वरोधिने च नमः श्रुताय च श्रेण्याय च नमोदन्तभ्याय च हनन्याय च अस्त्राश्च सुराश्रेष्ठ कुमकुमगता सुशोभिता मया निवेदितां भक्तग्रहाणां परमेश्वर भगवते शान्ताशिवानां समीपत्रं समर्पयामि अर्घदतोरं समर्पयामि श्रीमृत्युञ्जयाय